हरि ओं नमो नमः। मम नाम डॉक्टर अंशुल कुमार दुबे। मम अध्ययनं केन्द्रीयसंस्कृतविश्वविद्यालयस्य प्राक्तनं राष्ट्रीयसंस्कृतसंस्थानस्य भोपाल् परिसरस्य प्राक्शास्त्रीकक्षातः आचार्यकक्षां यावत्, ततः राष्ट्रीयपात्रतापरीक्षा यां परीक्षायां उत्तीर्ण्य कनिष्ठशोध अध्येता छात्रवृत्तिं प्राप्य लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालय नवदेहलीतः विद्यावारिधिं मया कृतं। सम्प्रति अहं ज्योतिषम् अधिकृत्य अत्र किञ्चित् प्रस्तोष्यामि। यथा उक्तं सर्वज्ञानमयो हि स, अथवा सर्वं वेदात् प्रसिद्ध्यति। तत्र कथं सर्वज्ञानमयो हि स इति वेदाः वर्तन्ते। उक्तं वेदशब्दस्य अर्थः शब्दस्य धातुः वर्तते विज्ञाने, अतः ज्ञानस्वरूपाः वेदाः। तत्र ज्ञानस्वरूपाः वेदाः ते ज्ञानस्वरूपपुरुषाः वेदाः। पुरुषस्य षडङ्गानि विद्यन्ते, तत्तद् वेदस्य षडङ्गानि शिक्षा, कल्पनिरुक्त, व्याकरण, छन्द, ज्योतिषम्। उक्तं शब्दशास्त्रं मुखं ज्योतिषं चक्षुषी श्रोत्रमुक्तं निरुक्तं च कल्पः करौ, या तु शिक्षास्य वेदस्य सा नासिका पादपद्मद्वयं छन्द आदिर्बुधे। तत्र उक्तं ज्योतिषं चक्षुषी, वेद चक्षुषी इत्युक्ते ज्योतिषं चक्षुरूपेण राजते। वेदचक्षुः किलेदं स्मृतं ज्योतिषं मुख्यतः चाङ्गमध्यश्यते नोच्यते, संयुतोऽपितरैकरणनाशादिभिः चक्षुषाङ्गेन हीना न किञ्चित् करा इति। चक्षुषाङ्गेन वेदाङ्गस्य यद् स्थितिः वर्तते ज्योतिषशास्त्रस्य तद्विषये उक्तं। तत्र सिद्धान्तशिरोमणौ एव स्कन्धत्रयाणां मध्ये सिद्धान्तस्कन्धस्य वर्णनमपि प्राप्यते। किन्तु सर्वप्रथम एवम् अपि ज्ञातव्यं यत् ज्योतिषशास्त्रस्य 18 आचार्याः आसन्। सूर्यः पितामहो व्यासो वसिष्ठोत्तरी पराशरो नारदो च्यवनो यवनो मनु भृगु इत्यादयः। तेषां सर्वेषामपि स्कन्धत्रयेषु ग्रन्थाः उपलब्धाः आसन् प्राचीनकाले, सम्प्रति नोपलभ्यन्ते। किन्तु मूलतः पञ्चसिद्धान्ताः पञ्चसिद्धान्तिकायां वर्णिताः। इतोपि पाराशरस्य पाराशरतन्त्रं सङ्ग्रहग्रन्थः वर्तते। बृहत्संहितायां भट्टोत्पलस्य ग्रन्थेषु बहुत्र तत्र तेषां सिद्धान्तानाम् आचार्याणां वर्णनं प्राप्यते। अतः 18 आचार्याः ज्योतिषशास्त्रस्य विद्यन्ते। स्कन्धत्रयेषु विभक्तं स्कन्धत्रयाणां विषये उक्तं सिद्धान्तसंहिता होरारूपं स्कन्धत्रयात्मकं ज्योतिषशास्त्रनिर्मलं चक्षु होराशास्त्रमनुत्तमम्। तत्र सिद्धान्तस्कन्धः स गणिताधारीकृत्य ग्रहाणां विवेचनं यत्र भवति राशीनां नक्षत्राणां माध्यमेन, तद्वदेव होराशास्त्रं वर्तते। अहोरात्रमाध्यमेन होरेति होरात्रविकल्पमेके वाञ्छन्ति पूर्ववर्णलोपात् तत्र होराशास्त्रम् इति तत्र वराहमिहिरः वक्ति। तत्रापि संहिताशास्त्रं, तत्र संहिताशास्त्रे भौगोलिकफलानां वर्णनं वर्तते, वास्तुशास्त्रस्य वर्णनं वर्तते, समर्गामर्गस्य वर्णनं वर्तते, वृष्टिविज्ञानस्य वर्णनं वर्तते, हयलक्षण, गजलक्षण, पुरुषलक्षण, स्त्रीलक्षणादीनां विषयाणां वर्णनं वर्तते, गोचरविषयाणां वर्णनं वर्तते, युद्धादीनां लक्षणं वर्तते। तत्र संहिताग्रन्थे वर्तते। इतोपि तत्र पञ्चस्कन्धानामपि वर्णनं कुत्रचित् ग्रन्थेषु प्राप्यते। तत्र गोल, ताजिक आदीनाम् अन्यानां स्कन्धानामपि वर्णनं कुत्रचित् भवति इति। पञ्चस्कन्धात्मकं त्रिस्कन्धात्मकं ज्योतिषशास्त्रमिति विद्यते। अत्र मूलाधाररूपेण उक्तं यथा शिखा मयूराणां नागानां मणियो यथा तद्वद् वेदाङ्गशास्त्राणां ज्योतिषं मूर्धनि संस्थितम्। अत्र उक्तम् आचार्येण यत् ज्योतिषं मूर्धनि संस्थितम्। अत्र कथं ज्योतिषं मूर्धनि संस्थितं? यथा शिखा मयूराणां शिखा वर्तते, नागानां मणिः वर्तते, तद्वदेव ज्योतिषं वेदाङ्गेषु राजते। किमर्थं राजते? वेदास्तावत् यज्ञकर्मप्रवृत्ता यज्ञाः प्रोक्ताः ते तु कालाश्रयेण शास्त्रादस्मात् कालबोधो यथा स्यात् वेदाङ्गत्वं ज्योतिषस्य युक्तमस्मात्। एवं प्रकारेण यज्ञस्य
कालनिर्धारणकार्य वेदस्य कर्म यज्ञकर्म तस्य कालनिर्धारणार्थं ज्योतिषशास्त्रस्य उपयोगः भवति। अतः तत्र ज्योतिषं वेदाङ्गं वर्तते। तत्र तस्य लब्धाचार्यस्य ज्योतिषं वर्तते। तत्र मूलरूपेण तत्र सिद्धान्ताधिकृत्य गणितम् अधिकृत्य एव तस्य निर्माणं जातं। पुनः विकासक्रमे होराशास्त्रस्य संहिताशास्त्रस्य अपि अन्यशास्त्राणामपि तत्र संयोगः अत्र जातः। तत्र उक्तं सिद्धान्तस्कन्धस्य विस्तृतविवेचनं सिद्धान्तशिरोमणौ वर्तते। तत्र सिद्धान्तस्य लक्षणमपि तैः उक्तं त्रुट्यादिप्रलयान्तकालकलनामानप्रभेदाक्रमात् चारश्च द्विषदां द्विधा च गणितं प्रश्नास्तथा सोत्तराः भूधिष्ण्यग्रहसंस्थितेश्च कथनं यन्त्रादि यत्रोच्यते सिद्धान्तः स उदाहृतोऽत्र गणितस्कन्धप्रबन्धे उदैः। आचार्येण उक्तं त्रुट्यादि प्रलयान्तकालकलना। सर्वप्रथम उच्यते त्रुटिः कालो नाम किम्? तत्र सूच्या भिन्ने पद्मपत्रे त्रुटिरित्य विधीयते। तत्र सूचीमाध्यमेन पद्मपत्रभेदनकालः नाम त्रुटिः। सूच्या भिन्ने पद्मपत्रे त्रुटिरित्य विधीयते। तत्षष्ट्या लिखितं प्रोक्तं तत्षष्ट्या प्राणोच्यते। एवं प्रकारेण तत्र वर्णनं वर्तते। किन्तु अत्र एवं उक्तं कालप्रभेदः कालो नामपि सिद्धान्तस्कन्धे द्विविधः। एकः लोकानाम् अन्तर्कृतकालः, द्वितीयः तत्र वर्तते गणनात्मकः कलनात्मकः कालः। यः गणनात्मकः कलनात्मकः कालः तदपि द्विविधत्वं धार्यते। कथं? मूर्तत्वम् अमूर्तत्वं च, स्थूलत्वं सूक्ष्मत्वं। यद् अमूर्तत्वं वर्तते तस्य व्यवहारे प्रयोगः न भवति। यथा त्रुट्यादिकालः अमूर्तः, यः मूर्तः तस्य व्यवहारे प्रयोगः भवति। तत्प्रयोगेषु तत्र 9विधकालमानानां 10विधकालमानानामपि प्रयोगः तत्र मूर्तकाले भवति। प्राणादिकथितो मूर्तः, प्राणादिकालः मूर्तकालः। तत् 9विधकालमानानाम् अथ च 10विधकालमानानां किमर्थं श्रीपतिना 10विधकालमानानां वर्णनं कृतं। तत्र सिद्धान्तशिरोमणौ अपि उक्तम् एवं प्रथममानवदैवजैव पैत्रार्क्ष शौरेन्दवसावनानि ब्राह्मञ्चमाने नवमं प्रमाणं ग्रहास्तु साध्या मनुजैस्समानात्। एवं प्रकारेण 9विधकालमानानां, किन्तु श्रीपतिना अत्र आश्वर्मानम् अपि पृथक् रूपेण स्वीकृतं। तत्र मानवमानं नाम मनोर्मानम्। 81 महायुगानाम् एकं मन्वन्तरकालं मनोकालं भवति। एवं 14 मनवाः भवन्ति। वैवस्वतमनुः सम्प्रति प्रचलति। अतः मानवमानस्य प्रयोगः भवति। मानवदैवजैव दैवमानम् एकं मनोरमानस्य, एकं मानवमानस्य, एकं सौरमानस्य इत्युक्ते एकवर्षस्य एकम् अहोरात्रं देवानां दिव्यलोकनिवासिनां भवति। उत्तरगोले देवानां दिनं, दक्षिणगोले देवानां रात्रि। एवं प्रकारेण असुराणामपि एवमेव भवति। तत्र सुमेरुपर्वते देवाः निवसन्ति, कुमेरुपर्वते असुराः निवसन्ति इति। मानवदैवजैव। पुनः जैवमानम् इत्युक्ते जीवं गुरोर्मानं, गौरवमानं। 12 गुरोर्याता भगणा वर्तमानकै राशिभिः सहिता शुद्धा षष्ट्याशीर्विजयातया। एवं प्रकारेण तत्र गुरोर्मानं भवति। गुरुः प्रतिवर्षं स्वराशिम् एकराशिं गच्छति। अतः 12 वर्षे एव तस्य एकभगणपूर्तिः भवति। गौरवमानेन तत्र संवत्सरस्य ग्रहणं पञ्चाङ्गेषु भवति। दैवजै पैत्रमानं यथा तत्र एकं मासात्मकं देवानां पितृजनानाम् अहोरात्रं भवति। पितृजनाः तत्र विदूर्धभागे निवसन्ति इति शास्त्रीयप्रमाणं तत्र सिद्धान्तशिरोमणौ वर्तते। विदूर्धभागे पितरो वसन्ता। तत्र विधुः इत्युक्ते चन्द्रमायाः ऊर्ध्वभागे पितृलोकः वर्तते। तेषां यदा अमावास्या भवति तदा तेषां मध्याह्नकालम्। अतः पितृलोकानां कृते भोजनादीनां यत् विधानं वर्तते धर्मशास्त्रेषु तत् अमावास्यायां भवति। तथा तेषां मध्यरात्रिः पूर्णिमायां भवति। किमर्थं? सूर्यः यदा चन्द्रतः ऊर्ध्वस्थानतः अधः आगच्छति तदा पूर्णिमा भवति।
सार्धसप्तमी शुक्लपक्षे, सार्धसप्तमी सार्धष्टमी कृष्णपक्षे तेषां सूर्योदयः सूर्यास्तः भवति। एवं प्रकारेण तत्र शशिमानं चान्द्रमानं भवति। एवं पृथङ्मानं दैवदेव पैत्र ऋक्षमानम् इदानीं यदा एकः ऋक्षः नक्षत्रम् उदयं यान्ति पुनः तस्य उदयः भवति तत् नक्षत्रमानं। पैत्राक्ष शौरेन्दवसावनानि शौरमानं राशिप्रवेशकालस्य नाम संक्रान्ति सा सूर्यस्य एव भवति। तत्र 12 संक्रान्तयः वर्षे भवन्ति। पुनः प्रतिदिनं सूर्यम् एकम् अंशात्मकं भोगं कृत्वा 30 दिवसेषु एकं राशिं परिवर्तयति। तद्वत् प्रकारेण सौरमानं भवति। पुनः सौरेन्दव इन्दुमानं सूर्यचन्द्रमा अमावास्यायाम् एकस्मिन्नेव स्थाने निवसन्ति। इत्युक्ते अमरकोशे उक्तं दर्शः सूर्येन्दुसङ्गमः। सूर्यचन्द्रयोः सङ्गमः दर्शान्ते भवति। दर्शान्ते तत्र यदा सूर्यः चन्द्रश्च एकस्मिन्नेव राशौ समाने अंशे समानकलायां विकलायां वर्तन् द्वयोः स्थितिः भवति तदा पुनः चन्द्रः स्वगतिवेगात् चलति। प्रत्येकस्मिन् दिने चन्द्रः 13 अंशात्मकं मध्यममानेन गमनं करोति। सूर्यः एकांशमानेन गमनं करोति। द्वयोः मध्ये 12 अंशात्मकम् अन्तरं भवति। तद् अंशात्मकम् अन्तरं नाम तिथि नाम चान्द्रदिनं। यदा सूर्यः स्वराशिं स्थितं भूत्वा गच्छति तदा 15 दिवसानां मध्ये 12 अन्तरं यदा भवति तदा 15 दिवसेषु सूर्यचन्द्रयोः मध्ये 80+100 अंशात्मकम् अन्तरं भवति। तद् दिवसे पूर्णिमा इति तिथिः भवति। पूर्णिमायां यद् मासः यद् नक्षत्रं भवति तन्नक्षत्राधारेण तस्य मासस्य नामकरणं वर्तते। इयं वैज्ञानिकी घटना वर्तते। तत्र वैज्ञानिक आधारेण यदा चन्द्रः यस्मिन् नक्षत्रे वर्तते तस्य नक्षत्रस्य पार्श्वे वर्तते तदा एव तस्य मासस्य तन्नाम। यथा कृत्तिकायाः पार्श्वे कार्तिकमासम्, अश्विनी नक्षत्रस्य पार्श्वे अश्विन् मासं, पुनः चित्रायाः पार्श्वे चैत्रमासम्। एवं प्रकारेण तत्र मासानां वर्णनं भवति। पुनः सावनमानम् उदयात् उदयं भानो भूमि सावनवासरा। अत्र भूभ्रमणम् अपि सिद्धं भवति सूर्यसिद्धान्तकारेण यत् भूमि सावनवासरा इत्युक्ते भुवोः भ्रमणम् अत्र सिद्धं भवति इति कपिलेश्वरमहोदयेन अस्मिन् परिभाषायाम् उक्तं। तद्वत् भास्कराचार्येण उक्तं यिनोदयद्वयान्तरं दिनं तदर्कशावनं दिनं तदेव मेदिनी दिनम् इति सावनमानं भवति। प्रतिदिनं सूर्यः उदेति उदयकालात् अपर उदयं यावत् एकं सावनं दिनं भवति। 300 सावनदिवसेषु एकं सावनमासः पुनः सावनवर्षः। एवं प्रकारेण सावनस्य प्रत्यक्षीकरणं प्रत्यक्षतया भवति। अतः तस्य एव आहरगणे ग्रहणः भवति। सावनाहरगणः इति उक्तं। ब्राह्मञ्च कालम् एवं प्रकारेण तद्वत् ब्राह्ममानमपि भवति। यदा 1000 महायुगानां ब्रह्मणा दिनं 1000 युगानां ब्रह्मणा रात्रि इति भवति। ब्राह्ममानम् एवं प्रकारेण प्रयुज्यते। अत्र मानेषु चतुर्भिर्व्यवहार्यमानानां प्रवृत्तिः अपि भवति इति भास्कराचार्येण उक्तं। किम् उक्तं? वर्षायनर्तुयुगपूर्वकमत्र सौरान् मासास्तथा च तिथ्या तुहिनांशुमानात् यत्कृच्छ्रसूतकचिकित्सितवासराद्यं तत्सावनाच्च घटिकादिकमार्क्ष्यमानात्। एवं प्रकारेण वर्ष अयन ऋतु इति सौर युग इति सौरमानेन सिद्ध्यन्ति। सौरमानेन प्रयोगः भवति। पञ्चाङ्गस्य प्रयोगः। मासास्तथा च तिथ्या तुहिनांशुमानात् मास तिथि एवं चान्द्रमानात् सिद्ध्यति। यत्कृच्छ सूतकचिकित्सितवासराद्यं चिकित्सा मुहूर्तम् इत्यादीनां कृच्छ व्रतानाम् आचरणं तत्सावनमानेन भवति। घटिकादिकमार्थमान् घटी पल विपलानां प्रयोगः नक्षत्रमानेन भवति। एवं प्रकारेण चतुर्भिर्मानानां प्रयोगः भवति। तत्र मानप्रभेदः क्रमात् इति सिद्धान्तलक्षणे पूर्वम् उक्तम्। एवं प्रकारेण मानानां प्रयोगः भवति। मानप्रभेदः क्रमात् चारश्च द्विषधाम्। इदानीं चारः तदा चारोपि अष्टविधः वर्तते। वक्रातिवक्रा विकला मन्दा मन्दतरा समा तथा शीघ्रतरा शीघ्रः ग्रहाणाम् अष्टधा गति। एवं प्रकारेण अष्टविधगतयः वर्तन्ते।
तत्रापि यथा चतुर्भिर्व्यवहारीयमानानां प्रयोगः भवति नवविधकालमानेषु तद्वत् अष्टविधगतिषु अष्टविधचारेषु पञ्चविधगतयः मूलरूपेण उच्यन्ते। तत्र किम् उक्तं? वक्रातिवक्रा विकला मन्दामन्ततरासमा तथा शीघ्रतरा शीघ्रा ग्रहाणामष्टधा गति। एवमेव अग्रे उक्तं सूत्रसिद्धान्ते तत्रातिशीघ्रा शीघ्राख्या मन्दामन्दतरासमा तथा शीघ्रतरा शीघ्रा ग्रहाणां पञ्चधा गति। एवं प्रकार मूलरूपेण तत्र तेषां तत्र अनुभावः भवति अन्यगतीनां। तत्र मानप्रभेदाचारस्य दुष्यतां द्विधा च गणितं। तत्र व्यक्तमव्यक्त द्विविधगणितमुक्तम्। एवं प्रकारेण गोलाध्याये उक्तं द्विविधगणितमुक्तं व्यक्तमव्यक्तयुक्तं तदवगमननिष्ठा शब्दशास्त्रे प्रतिष्ठा यदि भवति भवेदं ज्योतिषं भूरिवेदम्। एवं प्रकारेण तत्र व्यक्तगणितस्य अव्यक्तगणितस्य प्रयोगः वर्तते। व्यक्तगणिते किं? व्यक्तगणिते पाटीगणितं तत्र गुणनभजनयोगऋण वर्गवर्गमूलादीनां भिन्नपरिकरमाष्टकानां व्यस्तत्रैराशिक चतुर्राशिकं राशिकादीनां क्षेत्रव्यवहारादीनां वर्णनं श्रेणीव्यवहारादीनां वर्णनम् अङ्कपाशादीनां वर्णनं यत्र भवति तद्वर्तते अङ्कगणितं पाटीगणितं। द्वितीयं वर्तते अव्यक्तगणितं बीजगणितं। तत्र वर्तते संकलनं व्यवकलनम्। अव्यक्त अङ्काः वर्तन्ते यावत् तावत् नीलक पीतक इत्यानुसारेण तत्र तेषाम् अव्यक्त अङ्कानां योगः संकलनं व्यवकलनं। पुनः तत्र कथं योगः योगे युति स्यात् क्षयोर्वा धनरणयोरन्तरमेव योगः संशोध्यमानं सुमरणत्वमेति स्वत्वं क्षया तद्युतिरुक्तवच्च। एवं प्रकारेण तत्र वर्णनं वर्तते। द्विविधगणितमुक्तं व्यक्तमव्यक्तित्वम् इति भवतः। तत्र मानप्रभेदाक्रमात् चारश्च दुष्यतां द्विधा च गणितं प्रश्नस्तथा सूत्रः। प्रतिप्रश्नं प्रश्नानां वर्णनमपि वर्तते। यथा गोलस्वरूपप्रश्नाध्यायः सिद्धान्तशिरोमणि वर्तते महाप्रश्नाधिकारः इति सिद्धान्ततत्त्वविवेके वर्तते। तत्र प्रश्नानां वर्णनं पुनः तेषाम् उत्तरम् आचार्यैः प्रदत्तम् इति सिद्धान्तस्कन्धानां मध्ये सिद्धान्तग्रन्थे सिद्धान्तप्रबन्धेषु वर्तते। भूधिष्ण्यग्रहसंस्थितेश्च कथनं? पृथिव्याः वर्णनं नक्षत्राणां वर्णनं लम्बांश अक्षांशादीनां वर्णनं ग्रहाणां वर्णनं ग्रहाणाम् उदयास्तं यथा समागमः शशाङ्केन सूर्येणास्तमनं सह पञ्चताराग्रहाणां चन्द्रेण समागमः भवति सूर्येण अस्तमनं भवति। तत्र अस्तमनमपि द्विविधं वर्तते। एकः क्षितिजानुरोधात् द्वितीयः सूर्यानुरोधात्। क्षितिजानुरोधात् यथा सूर्यः उदयः भवति तद्वत् चन्द्रोदयः तद्वत् भौमोदयः तद्वत् बुधोदयः एवं अस्तमपि भवति। तद्वत् चन्द्रस्य उदयास्तं सूर्येण अपि भवति। सूर्यः यदा चन्द्रः यदा सूर्यात् द्वादश अंशात्मक अन्तरेषु अल्पः भवति तदा चन्द्रास्तं भवति। एवं प्रकारेण एकादशामरिज्यस्य तिथिसङ्ख्यार्कजस्य च 10 सप्ताह भूमिपुत्रस्य 10 सप्ताधिकास्तथा। एवं प्रकारेण तत्र ग्रहाणां कालांशेन अस्तमनं सूर्येण भवति। तत्र भूधिष्ण्यग्रहसंस्थितेश्च कथनं? यन्त्रादि यत्रोच्यते। यन्त्राणां वर्णनमपि वर्तते। यन्त्राणां विषये कालिदासेन उक्तम्। अहं तस्य श्लोकम् अत्र श्रावयामि। नाड्याद्यो जनुषी स्फुटश्च समया सङ्कोश्च यन्त्रादिभिः साध्यो हर्निशमत्र सायन रवे स्यादिष्टकालादपि खेटान् दृग्गणितैक्यजान् स्फुटतरान् रास्यादिकान् साधयेत् भावान् सन्धियुतान् गुरोस्तकृपया साह्लादचित्तः सुधि। यन्त्राणां माध्यमेन तत्र यन्त्राणामपि द्विविधत्वं वर्तते। चलयन्त्रम् अचलयन्त्रं। चलयन्त्राणां वर्णनं तत्र सिद्धान्तग्रन्थेषु यन्त्राध्याये वर्तते। अचलयन्त्राणां वर्णनं वेदशाला ग्रन्थानां मध्ये अथ च ये वेदशालाः वर्तन्ते भारते यथा जयपुरे देहल्याम् अवन्तिकायां मथुरायां काश्यां तत्र वेदशालाः वर्तन्ते। शिलाखण्डानां माध्यमेन वेदशालाः वर्तन्ते। तत्र रामयन्त्रं सम्राट्यन्त्रं क्रान्तिवृत्तयन्त्रं राशिबलयन्त्रं 12 राशीनां बलयन्त्राणां तेषां तत्र मध्याह्ने तदा याम्योत्तरलङ्घनं कदा भवति अक्षांश लम्बांश क्रान्त्यांश क्षितिज्या कुज्या चरज्या आदीनां यत् त्रिप्रश्नाधिकारीयविषयाणां स्टैण्डर्ड् टैम् तत्र लोकल् टैम् इत्यादिकान् आङ्ग्लभाषायाम् अहं वदामि
तत्तेषामपि वर्णनं तत्र भवति। अतः तत्र वर्णने ये विषयाः आगच्छन्ति तेषां तत्र यन्त्राणां माध्यमेन भवति। सूक्ष्मतया गणितस्य परीक्षणार्थम् अपि यदा मेषादीनां तुलादीनां मध्याह्नकालिकी या छाया सा पल्भा भवति, यदा सायं सूर्यः मेषादिराशौ भवति, सा छायायाः मापनमपि तत्र वेधशालासु शङ्कुमाध्यमेन भवति। शङ्कु तत्र प्राणः भवति सिद्धान्तज्योतिषे। एवं प्रकारेण तत्र यन्त्रादि यत्र उच्यते, एवं प्रकारेण सिद्धान्तप्रबन्धस्य वर्णनं यन्त्रादि यत्र उच्यते सिद्धान्तः स उदाहृतोत्तरगणितस्कन्धप्रबन्धे बुधैः। एवं प्रकारेण तत्र सिद्धान्तज्योतिषे सर्वेषां तत्र वर्णनं वर्तते। किन्तु तत्र तत्र त्रुट्यादि प्रलयान्तकालकलनात् तत्र प्रलयकालानामपि चतुर्विधत्वं वर्तते। ब्राह्मीलये ब्रह्मदिनान्तकाले एवं प्रकारेण तत्र वर्णनं वर्तते। दिने दिने यन्म्रियते हि उपै भूतानि यत् ब्रह्मतनुं विशन्ति। एवं प्रकारेण लयः चतुर्विधत्वं लयश्चतुर्धा इति सिद्धान्तशिरोमणौ आचार्येण उक्तम्। इतोपि बहु तत्र सिद्धान्ते वर्णनं भवितुं शक्नोति। अहम् इदानीम् अत्रैव विरमामि। विस्तरात् धन्यवादः।